स्वाहा ओम स्वाहा ओम भूर्भुवः स्वाहा ओम आदित्यादिनवग्रहणमस्तुभ्यां सुप्रीतो भव पावके यदर्थे क्रियते होमः तद्कार्यं सफलं कुरु। ओम भो भगवान् आदित्यादिनवग्रहदेवता यो योग्य सन्तुष्ट भव फलतु भव वरदाय भव मङ्गलं देहि शान्तिं कुरु। नमो नमः। एतत् पुष्पाञ्जलि आदित्यादिनवग्रह रूपनाम स्वाहा आदित्यादिनवग्रह स्वाहा आदित्यादिनवग्रह इष्टदेवताभ्यो स्वाहा आदित्यादिनवग्रह पुत्रदेवताभ्यो स्वाहा आदित्यादिनवग्रह वरदेवताभ्यो स्वाहा आदित्यादिनवग्रह इष्टदेवताभ्यो स्वाहा स्वाहा भुव स्वाहा स्वाहा ओम भूर्भुवः स्वाहा ओम वं नमः ओम वं नमः विष्णुं तत्सदव्यासनासिद्धरासिद्धि भास्करे शुक्लपक्षे षष्ठं मान्तदौ परं ब्रह्म सान्निभद्रशान्त देव सर्वं संकल्पितः निर्वाणस्य अं सान्निभद्रश्री তৃতীয় দিবসে ভাগবত মহাপুরাণ যজ্ঞে রাসপঞ্চোধ্যায় শ্লোকসৈধায় ওম হোমাদ বিষ্ণুবৃধমাদি কর্মণে পূর্বিয়া ওম নমো ভগবতে বাসুদেবায় स्वाहा ওম নমো ভগবতে বাসুদেবায় स्वाहा ওম রাজসিংহায় स्वाहा ওম রাসপঞ্চোধ্যায় রাসপঞ্চোধ্যায় स्वाहा नमो श्रीरासभीक्षाणं भीस्मः ब्रह्मात्रिगयतां वृष्टिं द्रविद्वानां दर्पमाहं जयत्रीपूर्णदेवतां भक्तां परश्रीतामण्डलां स्वाहा श्रीमद्भगवद्दशमस्कन्धाय अगणिताध्याय श्रीरासपञ्चमोऽध्याय हंसेदमधारण उवाच ॐ प्रधानम् उवाच भगवानोऽपि शरदफूलमल्लिकां विद्वां विवदकृतां योगमुद्रेतं सायकं स्वाहा उरत्राद्रं कुम्भकं औरत्रेतं पङ्कजं प्रीतां धनमेवकं संश्रिद्धानम् इन्द्रदीर्घदर्शनं स्वाहा दृष्टावृत्तं सदा भक्ति रामनभ्यानवेवकं पञ्चमपवित्रताभिद्यं जद्गलं राममनोहरं स्वाहा नेमस्रं हृदयं दग्ध वर्धरं वर्जस्तात्विकं राक्षमेकनमहाभुजं जयत्रे कस्तुभस्रधा स्वाहा द्रयन्ते कस्तुरादित्यं सवृद्धाश्चमेवकं त्रयस्मृति संयुताया मेधवश्च जोषितं स्वाहा परश्रद्धानुश्रद्धतं प्रायस्नेनो त्रयोधरं सुसभ्राणि प्रतिद्रन्ति त्रयस्त्रीतभोजनं स्वाहा लिम्पं प्रेमजाहनम् आनच्च कुचलोचनं वृद्धाच्च वस्तभाकृतं प्रीतभरणं प्रवीकृतं गोविन्दं प्रीतमात्मनं नवतत्रं महोकृतं स्वाहा अन्तर्गृहीतागतं श्रद्धावत्संमेवकं कृष्णाकन्तरमहावृत्यं लोचनत्रयभूषितं स्वाहा दहं प्रविष्टानं तीव्रतां शुद्धाशुभनप्रधनं तमेव परमात्मनं रामश्रद्धानुजायतं स्वाहा श्रीराज उवाच स्वाहा कृष्णबिन्दु परमं कान्ति नक्तवृद्धानुमूनहं सुब्रह्माणं परमं श्रद्धा सत्तवृद्धानं स्वाहा श्रीसुको उवाच स्वाहा उक्त पुरुषोत्तमं चित्तानित्यं वेवकं जयन्ते तनमाहितं सत्तामेवकं सदा स्वाहा न चैवं विस्मयं कार्य भवता भगवत्कृतं यज्ञेश्वराय कृष्णं धृत्वमेदाकमुच्छ्रितं स्वाहा तादृष्टान् कामत्वं भगवानं वरदाकृतम् अत्र ते श्रेष्ठवाचनं सर्वसिद्धिमेव स्वाहा श्रीभगवानुवाच स्वाहा स्वागतं मे महाभागं प्रियं प्रीकरवप्रिदं वरदानस्यमेवकं तत्र वृद्धिनकरं स्वाहा राजनन्दस्यमेवकं तत्र विद्धस्यमेवकं जननी सर्वसिद्धदशासिद्धि राजसिद्धानरोचितां जमुनानिलयं सिद्धं। प्रभो वृद्धानशोभिता स्वाहा तत्श्रद्धं चिमयं गोष्ठे श्रद्धानि कृतसिद्धितां करद्रन्त्रे वत्सवाञ्च प्रायोत्रित्वमेवकं स्वाहा अथवा मन्दकिनिस्तथा यत्र विद्धश्चमेवकम् अगताहुत्पन्नं मे प्रियं तेनैव जानत्या स्वाहा भद्रा शुभ्रतृणाश्रिद्भिः परमधर्म हिमोन्निता दत्तानुकुल्लयं सर्वं जायपं दिवाकरं स्वाहा दूषितं दुर्भगं वृद्धि षोडश्रेष्ठानुदायकं प्रतिस्त्रीबृहत्तानां लोककृतं प्रतिकृतां स्वाहा अस्मावृद्धं प्रभुरस्य महानन्दाय स्वाहा। शुभानन्दाय स्वाहा। ॐ प्राणानन्दाय स्वाहा। ॐ सदानन्दाय स्वाहा। ॐ गुरुगणेभ्यो स्वाहा। ॐ वचनेभ्यो स्वाहा। ॐ कार्तिकाय स्वाहा। सर्वसुरेभ्यो स्वाहा। ॐ क्लीं श्रीं स्वाहा। स्वाहा स्वाहा ॐ क्लीं कृष्णाय स्वाहा। ॐ सच्चिदानन्द कृष्णादिपुरुषं हाहु स्वाहा। स्वाहा ओम भू स्वाहा ॐ ललिताय स्वाहा ॐ चन्द्रबलाय स्वाहा। ॐ श्रीरूपं मञ्जरीभ्यो स्वाहा। ॐ सर्वरङ्गेभ्यो स्वाहा। ॐ श्रीवृषभानुगणेभ्यो स्वाहा ॐ नारायणाय स्वाहा। ॐ वासुदेवाय स्वाहा ॐ अनिरुद्धाय स्वाहा ॐ बुद्धाय स्वाहा। ॐ वत्साय स्वाहा ॐ वत्साय दशवतारेभ्यो स्वाहा। ॐ पर्वतारेभ्यो स्वाहा। ॐ ममतावतारेभ्यो स्वाहा। ॐ सप्तवेशारेभ्यो स्वाहा। ॐ वैकुण्ठावतारेभ्यो स्वाहा। ॐ वैकुण्ठगोलोक स्वाहा ॐ गरुडागणेभ्यो स्वाहा ॐ सुचन्द्राय स्वाहा। ॐ सन्धिभ्यो स्वाहा। ॐ श्रीवृन्दावनाय स्वाहा। ॐ ब्रजवसंगमेभ्यो स्वाहा। महाकृष्णाय स्वाहा গেল দুবার काट दो काट दो काट दो इन्द्राय स्वाहा अग्नये स्वाहा तमाय स्वाहा हरिताय स्वाहा अरुणाय स्वाहा वायवे स्वाहा कुबेराय स्वाहा ईशानाय स्वाहा ब्रह्मणे स्वाहा अनन्ताय स्वाहा ॐ ওম ভূ স্বাহা ॐ ভুবস্বাহা যারা যারা এখনো প্রসাদ পাননি আপনারা প্রসাদ পেয়ে নিন। যিনারা এখনো প্রসাদ পাননি আপনারা তাড়াতাড়ি করে প্রসাদ পেয়ে নিন। ভূ স্বাহা ॐ औनित्यं घृणामग्रे नमः। ॐ घृणामग्रे इहा गच्छ इहा गच्छ इहा गच्छ इहा तिष्ठ इहा तिष्ठ इहा तिष्ठ व्यास देव्यास दुष्ट भयंकर कर्मणि सन्धि भव। ॐ गन्धं घृणामग्रे नमः। गन्धं पुष्पं घृणामग्रे नमः। रात्रिकं धूपदिवशिखां घृणामग्रे नमः। शुभवर्णितं समाधानाय ॐ घृणामग्रे नमः। ॐ घृणाक्षुर्वितं घृणामग्रे नमः। घृणामग्रे भू स्वाहा। ॐ भुवः स्वाहा। स स्वाहा। ॐ भूर्भुवः स्व स्वाहा। ॐ ब्रह्मार्पणं ब्रह्म ब्रह्म भवतु मे वकस्तं सदा रुद्राणां सर्वदा पूर्णां रसिष्वादिकरणकं भवम्। আর কি কাজ আছে? আহুতি এখানে উঠে ব্রাহ্মণে সকল মঙ্গল। ষষ্ঠী অনুকল্প পূর্ণপাত্র ষষ্ঠী অনুকল্প পূর্ণপাত্র ভোজ্যে ভরাব অধিপতয় বিষ্ণু দেবানম।